नमामीश्वरं सच्चिदानन्दरूपं लसस्कुण्डलं गोकुले भ्राजमानं यशोदाभियो लोखला परामृष्टमत्यन्तदो धृत्य गोप्या रुदन्तम् रुजन्तम् कराम्भोज युग्मेन सातङ्गनेत्रम् मुहुश्वासकम्ब त्रिरेखाङ्गकण्ठ स्थितग्रैव दामोदरम् भक्तिबद्धम् इति स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तं तदीयेषिदत्येषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शतावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपिह इदं देवपुर्नाथ गोपालबालं सदा मे मनस्याविरास्तां किमन्ये दं ते मुखा भोजमत्यन्तनीले वृतं कुन्तलैस्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याविरास्तामलं लक्षलाभये नमो देव दामोदरानन्द विष्णु प्रसीद प्रभो दुःखजालाभिमग्नम् कृपा दृष्टिवृष्ट्यादिदीनम् मामज्ञ मेध्यक्षि दृश्य कुबेरात्मजौ बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभा कृतौ च तथा प्रेम भक्तिं स्वकामे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते स्तु दामे स्फुरद्दीप्ति धामे त्वदीयोदरायथ विश्वस्य धामि नमो राधिकायै त्वदीय नमो नन्दलीलाय देव तुभ्यं नमो नन्दलीलाय देवाय तुभ्यं नमो नन्दलीलाय देवाय तुभ्यम्